ॐ श्रीगुरुभ्यो नमः। శ్రీమద్భగవద్గీత 13వ అధ్యాయం క్షేత్రక్షేత్రజ్ఞ విభాగ యోగం 26వ శ్లోకము. अन्ये त्वेवमजानन्तः श्रुत्वान्येभ्य उपासते तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणाः. ఈ ఆధ్యాత్మిక మార్గముల గురించి తెలియని వారు వాటి గురించి ఇతరుల దగ్గర విని ఆ సర్వోన్నత భగవానుని ఆరాధించటం మొదలుపెడతారు. ఇలా భక్తితో మహాత్ముల దగ్గర శ్రవణం చేయటం చేత వారు కూడా క్రమక్రమంగా ఈ జనన మరణ సంసార సాగరాన్ని దాటగలరు. अन्ये अन्ये त्वेवमजानन्तः त्वेवमजानन्तः अन्ये त्वेवमजानन्तः अन्ये त्वेवमजानन्तः श्रुत्वान्येभ्य श्रुत्वान्येभ्य उपासते उपासते श्रुत्वान्येभ्य उपासते श्रुत्वान्येभ्य उपासते अन्ये त्वेवमजानन्तः श्रुत्वान्येभ्य उपासते अन्ये त्वेवमजानन्तः श्रुत्वान्येभ्य उपासते तेऽपि तेऽपि चातितरन्त्येव चातितरन्त्येव तेऽपि चातितरन्त्येव तेऽपि चातितरन्त्येव मृत्युं मृत्युं श्रुतिपरायणाः श्रुतिपरायणाः मृत्युं श्रुतिपरायणाः मृत्युं श्रुतिपरायणाः तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणाः तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणाः। अन्ये अन्ये त्वेवमजानन्तः त्वेवमजानन्तः अन्ये त्वेवमजानन्तः अन्ये त्वेवमजानन्तः श्रुत्वान्येभ्य श्रुत्वान्येभ्य उपासते उपासते श्रुत्वान्येभ्य उपासते श्रुत्वान्येभ्य उपासते अन्ये त्वेवमजानन्तः श्रुत्वान्येभ्य उपासते अन्ये त्वेवमजानन्तः श्रुत्वान्येभ्य उपासते तेऽपि तेऽपि चातितरन्त्येव चातितरन्त्येव तेऽपि चातितरन्त्येव तेऽपि चातितरन्त्येव मृत्युं मृत्युं श्रुतिपरायणाः श्रुतिपरायणाः मृत्युं श्रुतिपरायणाः मृत्युं श्रुतिपरायणाः तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणाः तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणाः। अन्ये त्वेवमजानन्तः अन्ये त्वेवमजानन्तः श्रुत्वान्येभ्य उपासते श्रुत्वान्येभ्य उपासते तेऽपि चातितरन्त्येव तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणाः। మృత్యుం శ్రుతిపరాయణాః. అన్యే త్వేవమజానంతః. అన్యే త్వేవమజానంతః. శ్రుత్వాన్యేభ్య ఉపాసతే. శ్రుత్వాన్యేభ్య ఉపాసతే. తేపి చాతితరంత్యేవ. తేపి చాతితరంత్యేవ. మృత్యుం శ్రుతిపరాయణాః. మృత్యుం శ్రుతిపరాయణాః. అన్యే త్వేవమజానంతః శ్రుత్వాన్యేభ్య ఉపాసతే. అన్యే త్వేవమజానంతః శ్రుత్వాన్యేభ్య ఉపాసతే. తేపి చాతితరంత్యేవ మృత్యుం శ్రుతిపరాయణాః. తేపి చాతితరంత్యేవ మృత్యుం శ్రుతిపరాయణాః. అన్యే త్వేవమజానంతః శ్రుత్వాన్యేభ్య ఉపాసతే. అన్యే త్వేవమజానంతః శ్రుత్వాన్యేభ్య ఉపాసతే. తేపి చాతితరంత్యేవ మృత్యుం శ్రుతిపరాయణాః. తేపి చాతితరంత్యేవ మృత్యుం శ్రుతిపరాయణాః. అన్యే త్వేవమజానంతః శ్రుత్వాన్యేభ్య ఉపాసతే. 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 అన్యే త్వేవమజానంతః శ్రుత్వాన్యేభ్య ఉపాసతే. తేపి చాతితరంత్యేవ మృత్యుం శ్రుతిపరాయణాః. తేపి చాతితరంత్యేవ మృత్యుం శ్రుతిపరాయణాః. అన్యే త్వేవమజానంతః శ్రుత్వాన్యేభ్య ఉపాసతే. అన్యే త్వేవమజానంతః శ్రుత్వాన్యేభ్య ఉపాసతే. తేపి చాతితరంత్యేవ మృత్యుం శ్రుతిపరాయణాః. తేపి చాతితరంత్యేవ మృత్యుం శ్రుతిపరాయణాః. అన్యే త్వేవమజానంతః శ్రుత్వాన్యేభ్య ఉపాసతే. అన్యే త్వేవమజానంతః శ్రుత్వాన్యేభ్య ఉపాసతే. తేపి చాతితరంత్యేవ మృత్యుం శ్రుతిపరాయణాః. తేపి చాతితరంత్యేవ మృత్యుం శ్రుతిపరాయణాః. अन्ये त्वेवमजानन्तः श्रुत्वान्येभ्य उपासते। तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणाः। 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 सर्वं श्रीकृष्णार्पणमस्तु।